गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। अथ देव्या कवचम्। ॐ श्री चण्डी ब्रह्मा ऋषि अनुष्टुप् छन्दः चामुण्डा देवता अङ्कन्यासक्तमातरो बीजं दिग्वन्द्य देवता तत्त्वं श्रीजगदम्बा प्रतीर्थे सप्तशती पाठाङ्गत्वे जपे विनियोगः। ॐ नमश्चण्डिकाय। मार्कण्डुवाच। ॐ यद्गुहं परं लोके सर्वरक्षाकरं नृणां यन्न कदाचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मवाच। अस्ति गोवतं देव सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच शृणुष्वे महामणे। पदं शैलभूत्रे च दुधिं ब्रह्मचारिणी धृतिं चन्द्रघण्टे कूष्माण्डे चतुर्दकं पञ्चम स्कन्दमातेति षष्ठं कात्यायनीति च सप्तं कालरात्रि महागौरी चाष्टकं नवं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता उक्त्येतानि नामानि ब्रह्मणैव महात्मना। अग्निर्ध्वायमानसु शत्रुमध्ये गतो रणे विषमे दुर्गमे जैव भयार्ता शरणं गता न तेषा जायते किञ्चित् शुभं रणसङ्कटे नापदं दश पश्यामि शोकदुःखभयं न हि जयतु भगत्या स्मृता नून तेषा विधि प्रजायते ये त्वा स्मरन्ति देवेशि रक्षे ते तान्न संशय प्रेत संस्था तु चामुण्डा वाराही महिषासना गज समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी विषारूढ़ा कौमारी शिखिवाहना लक्ष्मी भस्मसना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषभ वाहना ब्राह्मणी हंस समारूढ़ा सर्वाभरणभूषिता इति मातर सर्वा सर्वयोग समन्विता नानाभरणशोभया नानारत्नप्रशोभिता दृश्यते रथसमारूढ़ा दिव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मूसुलायुधं खेटकं तोमरं चैव परशुपाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधानीथं देवानां च हिताय वै। नमोऽस्तु ते महारौद्रे महाघोर पराक्रमे महाबले महोदसाहे महाभय विनाशिनी त्राहि मा देवी दुष्प्रेक्षसे शत्रुणा भयवर्धने प्राज्ञा रजतु मामेन्द्रे अग्नियामग्निदेवता दक्षिणे हसु वाराही नैऋत्या खड्गधारिणी प्रचितयां वारुणे रक्षेद् वाभ्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐसन्यां शूलधारणे उधर्वं ब्रह्माणि मे रक्षेदस्ताद् वैष्णवी तथा एव ददिशु रक्षे चामुण्डा सर्ववाहना। जया मे जागृतं पातु विजया पातु विष्णिता अजिता बाबा सर्वे तु दक्षिणे चापराजिता शिखा मुदोतने रक्षे सुमा मूर्धन्ये व्यवस्थिता। मालाधरी ललाटे च भ्रुवौ रक्षेति सस्वनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिणी चक्षु चक्षुषोर्मध्ये श्रोतयोर्धारवासिणी कपोलो कालिका रक्षेत कर्णमूलेषु सागरे नासिकायां सुगन्धया च उत्रोष्टे च चर्चिका अधरे जामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिका चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च वंशे धनुर्धरे नीलग्रीवा बहिः कण्ठे नलिका ललगोपुरे स्कन्धयो खड्गिणी रक्षेद् बाहू मे वज्रधारिणी हस्तयोर्दण्डिणी रक्षेदम्बिका चाङ्गुलुषी च नखा च चुलेश्वरी रक्षेद् गुक्षौ रक्षेद् कुलेश्वरी अर्धनौ रक्षेन् महादेवी मनशोकविनाशिनी हृदय ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद् गुह गुहेश्वरी तथा पूतना कामिका मेढं गुदे महेशवाहिनी कट्यां भगवती रक्षे जारुणी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादां पृष्ठे च तेजसी पादाङ्गुलिशिशि रक्षेद पादस्थलवासिनी नखान् च केशास्य चैवोधर्वकेशिनी रोमकूपेषु कौबेरी त्वचं बागेश्वरी तथा रक्तमज्जा वसा मांसा अस्ति मेधांसि पार्वती अन्त्राणि कालरात्रि सपितं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणे स्थिता ज्वालामुखी नखज्वालाभेदा सर्वसन्दुषी शक्रं ब्रह्माणि मे रक्षेद छाया छत्रेश्वरी तथा अहंकार मनोबुद्धि रक्षेन् मे धर्मधारणे प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेद प्राण कल्याणशोभुना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी च त्वं रजस्तमश्चैव रक्षेन् नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशं कीर्तिं च लक्ष्मी च धनं विद्या च चक्रिणी गोत्रविन्द्राणि मे रक्षेत् पशु न मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मी भार्यां रक्षतु भैरवी पन्थानं सुबुधा रक्षेन् मार्गं क्षेमकरीं तथा राजद्वारे महालक्ष्मी वीर्जया सर्वतः एषिता रक्षाहीनं दुव्यतस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पद्मेकं जगज्जेतु यदि चेच्छुभमात्मनः कवचेनावृतौ नित्यं यत्र तत्रैव गच्छति तत्र तथार्थलाभः स विजयः सर्वकामिकः। यं यं चिन्यते कामं तं तं प्राप्नोति निश्चितं परमेश्वरतुलं प्राप्स्यते भूतले भुवान् निभर्यो जायते मदर्य संग्रामेषु पराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतो पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं यं पठेत् प्रत्यो नित्यं त्रिसन्ध्यया श्रद्धयान्वितः देवी कला भवेत् त्रैलोक्ये। स्वपराजित। जीवेद् सर्वसततं सङ्ग्रामपमृतु विवर्जित। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकदायक स्थावरं जङ्गं जैवगतिं चापि विद्वेषम् अभिचारिणि सर्वाणि मन्त्रयन्त्राणि भूचरा केराश्च जलजाश्च चोपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाग्रभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षस वेताला कूष्माण्डा भैरवदाय रशन्ति दर्शना दर्श कवचे हृदय संस्थिते मनोवस्थिर् भवेद् राज्ञ तेजो वृद्धिकरं परम्। यसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेद सप्तशतीं चण्डीं गृहीत्वा तु कवचं पुरा यावद् भूमण्डलं दधे सहशैलवनकाननं तावत्तिष्ठति मेदिन्या सन्तति पुत्रपौत्रके देहान्नते वर्मं स्थानं यदसुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते ब्रह्मरूपं शिवेन स मोदते। ॐ इति देव्या कवचं सम्पूर्णम्।